आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि झा। आदौ मुख्याः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी तकनीकी सम्बद्ध युवभिः वृद्धानां रक्षणार्थम् अन्तर्जालीय छद्म प्रकल्पानाम् अवरोधनार्थम् आह्वानं विहितवान्। उक्तं च यत् सर्वकारे डिजिटल अरेस्ट इत्याख्यस्य कोऽपि प्रावधानः नास्ति इति। आकाशवाण्याः मन की बात इति कार्यक्रमं सम्बोधयन् प्रधानमन्त्री मोदी राजनीतिक इतर पृष्ठभूमिकातः यूनः राजनीतिषु सम्मिलितुम् आग्रहं कृतवान्। 1 लाख युवकान् संयोजयितुं विशेषाभियानानि चालयिष्यन्ते इति तेन उक्तम्। प्रधानमन्त्रिणा समुदीरितं यत् एनसीसी इत्याख्ये संघे बालिकानां नामाङ्कनं 25% प्रायः 40% यावत् वर्धितमस्ति। अपि च शैत्यकालीन सत्रं श्वः आरभ्य डिसेम्बर मासस्य 20 दिनाङ्कं यावत् प्रचलेत्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी तकनीकी सम्बद्ध युवभिः वृद्धानां रक्षणार्थम् अन्तर्जालीय छद्म प्रकल्पानाम् अवरोधनार्थम् आह्वानं विहितवान्। उक्तं च यत् सर्वकारे डिजिटल अरेस्ट इत्याख्यस्य कोऽपि प्रावधानः नास्ति इति। मन की बात इत्यस्य 16,100तमे प्रकरणे सम्बोधयन् प्रधानमन्त्री नरेन्द्र मोदी सबलं प्रतिपादितवान् यत् वृद्धाः बालाः च अन्तर्जालीय छद्म प्रकल्पेन सर्वाधिकाः ग्रसिताः सन्ति। तेषां सुरक्षा सर्वेषां दायित्वमस्ति। हमें बार बार लोगों को समझाना होगा कि डिजिटल अरेस्ट नाम का सरकार में कोई भी प्रावधान नहीं है। ये लोगों को फंसाने का एक षड्यंत्र है। मुझे खुशी है कि हमारे युवा साथी इस काम में पूरी संवेदनशीलता से हिस्सा ले रहे हैं और दूसरों को भी प्रेरित कर रहे हैं। श्री मोदी घोषितवान् यत् आगामी वर्षे स्वामी विवेकानन्दस्य 62,200 वर्षस्य जन्म दिवसावसरे दिल्ली नगरे विकास भारत युवा नेता संवादस्य आयोजनं भविष्यति। स्वामी विवेकानन्दस्य जन्म दिवसस्य स्मरणार्थं देशे प्रतिवर्षं जनवरी मासस्य 12 दिनाङ्के युवा दिवसः आचर्यते। ग्राम खण्ड जनपद राज्येभ्यश्च चिताः एतादृशाः सहस्रद्वयं युवकाः भारत मंडपे संवादार्थं समागमिष्यन्ति। नए युवाओं को राजनीति से जोड़ने के लिए देश में कई तरह के विशेष अभियान चलेंगे। विकसित भारत यंग लीडर्स डायलॉग भी ऐसा ही एक प्रयास है। जो भारत के भविष्य का निर्माण करने वाले हैं उनके लिए ये बहुत बड़ा मौका आ रहा है। प्रधानमन्त्री केषाञ्चन युवानाम् उदाहरणं दत्तवान् ये समाजाय निःस्वार्थ भावेन कार्यं कुर्वन्ति, अन्येभ्यः अपि प्रेरणां यच्छन्ति। अद्यतन विदेश भ्रमणानां स्मरणं कुर्वन् प्रधानमन्त्री मोदी भारतीय मूलस्य जनाः भारतीय संस्कृतेः संरक्षणे प्रचारे च साहाय्यं कुर्वन्ति इति अवदत्। गुयाना देशे एकः मिनी इंडिया निवसति इति तथ्यं निर्दिश्य श्री मोदी उक्तवान् यत् गुयाना देशे भारतीय मूलस्य जनाः प्रत्येकस्मिन् क्षेत्रे देशस्य नेतृत्वं कुर्वन्ति। श्री मोदी इत्यनेन उक्तं यत् प्रथमवारम् उपनिषदानां स्लोवाक भाषायाम् अनुवादो विहितः। प्रधानमन्त्रिणा उक्तं यत् भारतस्य प्राचीन सागरीय क्षमता युक्तानां सम्बद्धानां प्रमाणानां संरक्षणार्थं देशे अपि अभियानं प्रचलति। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् एक पेड़ मा के नाम अभियानेन केवलं 5 मासेषु एव 6 कोटि वृक्षारोपणस्य महत्वपूर्णं कार्यं सञ्जातम्। अस्मिन् अभियाने देशस्य सर्वेभ्यः भागेभ्यः जनाः भागं गृहीतवन्तः इति ज्ञात्वा प्रधानमन्त्री प्रसन्नः अभूत्। इस अभियान ने 100 करोड़ पेड़ लगाने का अहम पड़ाव पार कर लिया है, वो भी सिर्फ 5 महीनों में। ये हमारे देशवासियों के अथक प्रयासों से ही संभव हुआ। एक पेड़ माँ के नाम अभियान अब दुनिया के दूसरे देशों में भी फैल रहा है।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी श्वः नवदिल्ल्याः भारतमण्डपे अन्ताराष्ट्रिय सहकारी गठबन्धनस्य वैश्विक सहकारी सम्मेलनस्य उद्घाटनं विधास्यति। अवधेयास्पदं वर्तते यत् भारते तावत् इदं सम्मेलनं प्रथमं वारम् आयोज्यते। अवसरेऽस्मिन् श्रीमोदी 25-द्विसहस्रतमवर्षस्य अन्ताराष्ट्रिय सहकारी वर्षस्य स्मारक डाकपत्रस्य विमोचनं विधास्यति। प्रायः 3,000 प्रतिनिधयः कार्यक्रमेऽस्मिन् भागं गृह्णन्ति। संसदीय कार्यमन्त्री किरेन रिजिजू इत्यनेन उक्तं यत् श्वः आरभ्य संसदः शिशिर सत्रे कस्यापि विषये चर्चां कर्तुं सर्वकारः सज्जः अस्ति। नवदिल्ल्यां सर्वदलीयोपवेशनानन्तरं पत्रकारैः सह वदन् रिजिजू महोदयः विपक्षदलेभ्यः आग्रहम् अकरोत् यत् ते सत्रस्य समये लोकसभायाः राज्यसभायाः च सुचारुरूपेण कार्यं सुनिश्चितुं कुर्वन्तु इति। सर्वदलीय सभायाः अध्यक्षत्वं रक्षामन्त्री राजनाथ सिंहः विहितवान्। अस्मिन् उपवेशने अनुप्रिया पटेलः, एल मुरुगन, सस्मित पात्रा, रामगोपाल यादवः, प्रमोद तिवारी, जयराम रमेशः च उपस्थिताः आसन्। सत्रमिदं श्वः आरभ्य डिसेम्बर मासस्य 20 दिनाङ्कं यावत् प्रचलेत्। अद्य 55तमे अन्ताराष्ट्रिय चलच्चित्र महोत्सवे क्रिएटिव माइंड्स ऑफ टुमारो CMOT इत्यस्य परिणामाः समुद्घोषिताः। समूह ग्रीन इत्यस्य गुल्लू चलच्चित्रं सर्वश्रेष्ठ चलच्चित्र पुरस्कारं विजितवत्। तदर्थं हि इत्यस्मै 5 लक्षरूप्यकाणां पुरस्कारो प्रदत्तः। अस्यैव चलच्चित्रस्य पुष्पेन्द्र कुमारः सर्वश्रेष्ठ नायकस्य पुरस्कारं प्राप्तवान्। लव फ्लिक सब्स्क्रिप्शन इति चलच्चित्रस्य विशाखा नायर सर्वश्रेष्ठा नायिकायाः पुरस्कारं प्राप्तवती। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्याम् अद्य सायंकाले ओडिसा पर्व इत्यस्मिन् कार्यक्रमे भागं गृह्णीयात्। जनान् च असौ तत्र सम्बोधयेत्। ओडिसा रिक्थस्य संवर्धनाय संरक्षणाय ओडिसा पर्व नवंबर मासस्य 22 दिनाङ्कतः 24 दिनाङ्कं यावत् आयोज्यते। एतस्मिन् वर्षे ओडिसा राज्यस्य समृद्ध रिक्थस्य विविध वर्णयुतानां सांस्कृतिक रूपाणां प्रदर्शन पुरस्सरं राज्यस्य सामाजिकं सांस्कृतिकं राजनीतिकं च लोकाचारं प्रदर्शितं जायते। अद्य ओडिसा पर्व इत्यस्य समापनं जायते इति अवधेयास्पदम्। राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखडः च अद्य हुतात्म दिवसमुपलक्ष्य गुरु तेग बहादुरं प्रति श्रद्धाञ्जलिं समर्पितवन्तौ। एकस्मिन् सामाजिक अन्तर्जालीय पटले राष्ट्रपतिः अब्रवीत् यत् गुरु तेग बहादुरः एकः महान् आध्यात्मिक मार्गदर्शकः, सत्यनिष्ठ देशभक्तः च आसीत्, यः प्रेमस्य एकतायाः भावनां सुदृढीकृतवान्। उपराष्ट्रपतिः अवोचत् यत् मानवतायाः मौलिकाधिकाराणां संरक्षणार्थं तस्य अद्वितीयं योगदानमस्ति। पुनरेकवारं मुख्याः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी तकनीकी सम्बद्ध युवभिः वृद्धानां रक्षणार्थम् अन्तर्जालीय छद्म प्रकल्पानाम् अवरोधनार्थम् आह्वानं विहितवान्। उक्तं च यत् सर्वकारे डिजिटल अरेस्ट इत्याख्यस्य कोऽपि प्रावधानः नास्ति इति। आकाशवाण्याः मन की बात इति कार्यक्रमं सम्बोधयन् प्रधानमन्त्री मोदी राजनीतिक इतर पृष्ठभूमिकातः यूनः राजनीतिषु सम्मिलितुम् आग्रहं कृतवान्। 1 लक्ष युवकान् संयोजयितुं विशेषाभियानानि चालयिष्यते इति तेन उक्तम्। प्रधानमन्त्रिणा समुदीरितं यत् NCC इत्याख्ये संघे बालिकानां नामाङ्कनं 25% मितात् प्रायः 40% यावत् वर्धितमस्ति। अपि च शैत्यकालीन सत्रं श्वः आरभ्य डिसेम्बर मासस्य 20 दिनाङ्कं यावत् प्रचलेत् इति वार्ताः।